नमस्कार पूजां करिष्ये। ओम गंगे चैवरे चैव गोदावरी सरस्वती नर्मदा सिंधु कावेरी जलेस्मिन् सन्निधं कुरु। कावेरी तुंगभद्रा च कृष्णवेणी च गौतमी कावेरी विख्याता पंचगंगा भगीरथाः आयतमं दुर्जक्षयकारकाः त्रिकोणेश्वर बालकोणेश्वर अभिषेक नमस्कार पूजां करिष्ये। अदात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसंकाशं त्रिनेत्रं पंचवक्त्रकं गंगाधरं दशभुजं सर्वाभरणभूषितं नीलग्रीवं दशाङ्गाङ्गं नागयज्ञोपवीतिनं व्याघ्रचर्मोत्तरीयं च वरेण्यमभयप्रदं कमण्डलवक्षसूत्राणां धारिणं शूलपालिनं ज्वलन्तं पिङ्गलजटासिकाबुद्ध्योतधारिणं वृषस्कन्धसमारूढम् उमादेहार्धधारिणम् अमृतेनामृतं शान्तं दिव्यलोकसमन्वितं दिग्देवतासमायुक्तं सुरासुरनमस्कृतं नित्यं च शाश्वतं शुद्धं ध्रुवमक्षरमव्ययम् सर्वव्यापिनमीशानं रुद्रं वै विश्वरूपिणम् एवं ध्यात्वाद्विजस्समेततो यजमानवेद अदातो रुद्रस्नानार्चनाभिषेकं विधिव्याख्यास्यामः आदिदेवते देवदेवते शुचि प्रहितो ब्रह्मचारी शुक्लवासा देवाभिमुखस्थित्वा आत्मनि देवताः स्थापयेत्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरणितमयो कामान्तसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयं धृतकृष्णपिङ्गाक्षं गजकृष्णं लम्बोदरं पञ्चमं च षष्ठं विघ्नमेव च सप्तमं विघ्नराजं च धूम्रवर्णं ददाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि सर्वमणिनरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थि विद्यां धनार्थि लभते धनं पुत्रार्थि लभते पुत्रान् मोक्षार्थि लभते गतिम् जमेत गणपति स्तोत्रम षड्वीर्मासये फलं लभेत संवत्सराणि सिद्धिं च लभते नात्र संशयः अष्टभ्य ब्राह्मणेभ्यः च लिखित्वा समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ओम प्रजनेरं मादिष्टलो वादयार विष्णुस्तेष्टलो हस्तयोर हरस्तिष्ठलो वाक्मोरेन्द्रस्तिष्ठलो पदयेन्द्रस्तिष्ठलो नासिकयोर वायुस्तिष्ठलो दैवयो चन्द्रादिष्ठेत कर्णयो वायुप्रतिष्ठेताम् फलाडेरुभ्यास्तिष्ठत मूर्त्यादिष्ठत शिरसि महादेवस्य शिखायां वामदेवस्य पुष्टे वनागिष्ठतो मृतसुरदिष्ठतो पादशिवशैलदिष्ठेताम् गदं तदो वै सर्वलोकने ज्वालामारभृतशिष्टन्तो यदा स्थानशम् वाम अग्निर्मये वाजिश्रितः वाग्हृदये हृदयं मये हृदयं ओम वामदेवाय नमो ज्येष्ठाय नमो श्रेष्ठाय नमः श्रेष्ठाय नमः फलविकरणाय नमो फलविकरणाय नमो परप्रमोदनाय सर्वभूतदमनाय नमो सर्वभूतदमनाय नमो नमः। अस्य श्री रुद्राध्याय प्रश्न महामन्त्रस्य अघोर ऋषिः अनुष्टुप् छन्दः संकर्षणमूर्ति स्वरूपो योऽसावादित्यः परमपुरुषः स एष रुद्रो देवता नमः शिवायेति बीजं शिवतरायेति शक्तिः महादेवायेति कीलकं श्री सांब सदाशिव प्रसादित्यर्थे जपे पारायण विनियोगः। ओम अग्निहोत्रात्मने अंगुष्ठाभ्यां नमः। ओम दशपूर्णमासात्मने दर्जनेभ्यां चतुर्मास्यात्मने नमः। हिरण्यवसुमन्दात्मने सर्वकर्तात्मने कर्तलपुरुषाभ्यां नमः। अर्घ्यहोत्रं हृदयाय नमः। ओम दशपूर्णमासात्मने शिरसे स्वाहा चतुर्मासंधिकाये वशनं हिरण्यवसुमन्दात्मने अदध्यानं आपादानवस्थलान्तभुवन ब्रह्माण्डमाविस्फुरद ज्योतिस्फाटिकलिङ्गमौलिनिसम्पूर्णेदवान्तामृतये हस्तोकाप्लुतमेकमीशमनिशं रुद्रानुवाकां जवन्नं ध्याये दीप्सितसिद्धये ध्रुवं विप्रविशिञ्चये शिवं ब्रह्माण्डव्याप्तदेहवसुधैमरुजावासमानाभुजङ्गैः कण्ठे कालाकबद्धाकलितजशिकलाश्चण्डकोदण्डहस्ताः ज्ञात्रं च मे सोश्च मे रसोश्च मे सीरं च मे लयश्च मृतं च मे पदं च मे यक्ष्मं च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वं च मे मित्रं च मे भयं च मे सुगं च मे सैनं च मे सुषा च मे सुदिनं च मे। ओम शांति शांति शांति। ओम नमो भगवते रुद्राय ओम नमो भगवते रुद्राय ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्यवहुतो दैशवे नमः। नमस्ते अस्तु तन्मने बाहुभ्यामुतते नमः। या दैशो शिवतमा शिवं भगवतेदनुः शिवास्य रव्यायातवतया नो रुद्रमणया या ते रुद्र शिवा तनूरघोरा पापकाशिनी तया नस्तनुवाचं समया गिरिशं तारुचागसे यामिषं गिरिशं तहस्मेऽपि वर्षस्तवे
शिवाङ्गिरिव्रतां कुरु माहि पुंसि पुरुषं जगत् शिवेन वचसा स्वाङ्गिरिसाक्षावदामसि यथा नः सर्वमिज्जगद यक्ष्मकुं सुमना असद् अध्यवोचदति वक्ता प्रथमो धैर्योऽभिषको अहिगुश्च सर्वां यम्वयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुणमुतभभृस्व मङ्गलः येचे मागुं रुद्राभिनो दिवसस्कृता सहस्रशो वैशाखं येन इमहे विश्वाभूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीनुषे अधो ये अस्य सत्त्वारोऽहं तेभ्यो नमः प्रमुञ्चनन्वनस्तमुभयोरात्नियोज्यां याश्च देहस्तैषवः पराता भगवोपाम् अमतत्वदनुस्तोमं सहस्राक्षतेषु दे निसेर्य शल्यानां मुखा शिवो न सुमना भव विद्यं धनुःकपद्मिनो विसङ्ख्यो बाणवागमुदा अने समया परिपूजा मुदते नमो बाहुभ्यां तव तन्वने परिते तन्वनो एतरस्मान्नक्तमस्तेऽस्तु भगवन् विश्वेश्वराय महादेवायन्यवाहवे सेनान्ये दिशाञ्जपतये नमो नमः वृक्षेभ्यो हरिकेशेभ्यः दीनां पतये नमो नमः बभ्रसाय विव्याधिनेनानां पतये नमो नमः हरिकेशायोपवीतिरे पुष्टानां पतये नमो नमः भवस्य हेते जगतां पतये नमो नमः रुद्राय ददाग्ने क्षेत्राणां पतये नमो नमः सूदाय हन्त्यायवनानां पतये नमो नमः रोहिताय स्तपतये वृक्षाणां पतये नमो नमः मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमः भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः कुच्छैर्घोषाय क्रन्दयते पत्नीनां पतये नमो नमः कृष्णमिताय दावते सत्त्वनां पतये नमः नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये नमो नमः खगोपाय निशङ्किने सेनानां पतये नमो नमो निशङ्किन इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचरवे परिचरायारण्यानां पतये नमो नमः सृकाविभ्यो चिकागुं सद्यो विष्णदां पतये नमो नमः उष्णीशने गिरिचराय कुलञ्चानां पतये नमो नमः इषुमध्यो तन्वाभिभ्यश्चवो नमो नमः आतन्वानेभ्यः प्रतिदानेभ्यश्चवो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्चवो नमो नमः स्यद्भ्यो विद्यद्भ्यश्चवो नमो नमः आसीनेभ्यः शयानेभ्यश्चवो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्चवो नमो नमः नमो नमः सभाभ्यः सभापतिभ्यश्चवो नमो नमः अश्वेभ्यो अश्वपतिभ्यश्चवो नमः नमः आव्याधिनीभ्यो विवेद्यन्तेभ्यश्चवो नमो नमः उगणाभिरूपेभ्यो विश्वरूपेभ्यश्चवो नमो नमः रथेभ्यो रथेभ्यश्चवो नमो नमो रथेभ्यो रथपतिभ्यश्चवो नमो नमः सेनाभ्यः सेनानिभ्यश्चवो नमो नमः शत्रुभ्यः सङ्ग्रहीतृभ्यश्चवो नमो नमः सक्षभ्यो रथकारेभ्यो नमो नमः स्वभ्यः स्वपतिभ्यश्चवो नमः नमो भवाय च नमो भ्राते च वर्षीयसे च नमो वृद्धाय च समृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशिरे च आशिराय च नमः शीघ्रियाय च शीघ्राय च नमो भूम्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च अपरजाय च नमः नमो मध्यमाय च अपकल्पाय च नमो जगन्याय च बुद्ध्याय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमो वर्वर्याय च खल्याय च नमः सोभ्याय च अवसान्याय च नमो वन्याय च कक्षाय च नमः स्रवाय च प्रतिस्रवाय च नमः आशुषेणाय च शिवदाय च नमः सूराय च विन्दते च नमो वर्गिणे च भरोदिने च नमो बिल्बने च कवचने च नमः स्मृताय च सुदसेनाय च नमो दन्तव्याय च हनन्याय च नमो दृष्णवे च प्रमुसाय च नमो धूताय च प्रहिताय च नमो निशङ्कने च शुद्मते च नमः स्तीक्षेषवे च युधने च नमः स्वायुधाय च सुतन्वने च नमः स्मृत्याय च वध्याय च नमः काठ्याय च नीत्याय च नमः सूध्याय च सरस्याय च नमो नाद्याय च वैसन्ताय च नमः गोप्याय च जावट्याय च नमो वर्षाय च आवर्षाय च नमो मेघ्याय च विद्युत्याय च नमः इंद्रियाय च आतप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः सिंहाय च वसुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च
नमस्तीर्थ्याय च कूल्याय च नमः भार्याय च आभार्याय च नमः प्रतरणाय च उद्धरणाय च नमः आतार्याय च आराध्याय च नमः